નમસ્તે બાળમિત્રો, નમસ્તે જિજ્ઞાબેન. નમસ્તે બાળમિત્રો, નમસ્તે ધારાબેન. બાળમિત્રો, આજે આપ સાંભળશો સંસ્કૃત સપ્તાહને અનુલક્ષીને વિશેષ સંકલિત કાર્યક્રમ સંસ્કૃતમ વધતું, અને આ કાર્યક્રમ રજૂ કરી રહ્યા છે ઓમ દયાનંદ આર્ય વૈદિક પબ્લિક સ્કૂલ અંજારના બાળમિત્રો. मम नाम अक्षरः. अहं षष्ठां कक्षायां पठामि. अहं सुभाषितं वदामि. अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते. जननी जन्मभूमिश्च स्वर्गादपि गरीयसी. भावार्थ. श्रीराम लक्ष्मणं कथयति यत् हे लक्ष्मणः, यद्यपि लङ्का स्वर्णमयी अस्ति तथापि लङ्कायां निवासः न मह्यं रोचते. यतः जननी जन्मभूमिः च इति द्वयं स्वर्गातः अपि श्रेष्ठम् अस्ति. अतः मातृभूमेः निवासः उचितः. उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथे. न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः. भावार्थ. वयं यानि कार्याणि कुर्मः तानि केवलम् इच्छायां सिद्ध्यन्ति. कार्यस्य सिद्ध्यन्ति परिश्रमः तु आवश्यकः एव. सिंहः यद्यपि शक्तिमान् भवति तथापि अहस्य कृते स अपि परिश्रमं करोति. सुप्तस्य हि सिंहस्य मुखे मृगाः स्वयम् एव न प्रविशन्ति. धन्यवाद. नमो नमः. मम नाम माहिरः. अहं चतुर्थं कक्षायां पठामि. अहम् एकं वार्तां वदामि. त्रयः धूर्ताः. तर्हि अवश्यं शृण्वन्तु. कस्मिंश्चित् ग्रामे मित्रशर्मा नाम ब्राह्मणः आसीत्. सः अतीव निर्धनः. कदाचित् सः ग्रामान्तरं गतवान्. तत्रत्यः भूस्वामी अतीव दयालुः आसीत्. सः ब्राह्मणाय दानरूपेण एकम् उत्तमम् अजं दत्तवान्. ब्राह्मणः तम् अजं स्वग्रामम् आनेतुम् उद्युक्तः, परन्तु अजः मार्गे इतस्ततः धावितुम् आरब्धवान्. अतः ब्राह्मणः तम् अनं स्कन्धे निधाय ग्रामाभिमुखं प्रस्थितः. तेन एव मार्गेण त्रयः धूर्ताः आगच्छन्ति स्म. ते ब्राह्मणम् अजं च दृष्ट्वा परस्परं चिन्तितवन्तः. कथञ्चित् एतं ब्राह्मणं वञ्चयित्वा अजम् अपहराम्. अनन्तरं तेषु एकः वेषपरिवर्तनं कृत्वा ब्राह्मणस्य पुरतः आगत्य उक्तवान्, भोः ब्राह्मणोत्तम, किम् एतत् अकार्यं करोति भवान्? शुनकं वहति किल? एतादृशं लोकविरुद्धं कार्यं न करणीयं. जनाः यदि पश्यन्ति तर्हि हसन्ति. ब्राह्मणः कोपेन उक्तवान्, किं भवान् अन्धः? अनं शुनकः इति वदति किल भवान्? कोपं न करोतु श्रीमन्. भवान् यथा इच्छति तथैव करोतु. भवतः स्कन्धे स्थितः तु शुनकः एव, न तु अजः. इति उक्त्वा सः धूर्तः गतवान्. किञ्चित् कालानन्तरं द्वितीयः धूर्तः आगतवान्. सः ब्राह्मणं दृष्ट्वा आश्चर्यम् अभिनयन् पृष्टवान्, किं भोः ब्राह्मणोत्तम, किमर्थं भवान् एवं करोति? इदानीं ब्राह्मणस्य मनसि संशयः उत्पन्नः. तथापि सः उक्तवान्, किं भोः, भवान् अपि अन्धः वा? अजं मृतवत्सः इति वदति किल? इति. धूर्तः, क्षम्यताम्, अहं वस्तुस्थितिम् उक्तवान्. भवान् यथा इच्छति तथा करोतु. इति उक्त्वा ततः गतवान्. पुनः तृतीयः धूर्तः आगतवान्. सः पृष्टवान्, भोः ब्राह्मण, किम् एतत् अकार्यं करोति भवान्?
गर्दभं स्कन्धे वहति किल भवतः बुद्धिः नास्ति किम् इति तदा ब्राह्मणः चिन्तितवान्। मम स्कन्धे अन्यः प्राणी एव अस्ति इति भाति। एकः शुनकः इति वदति, अन्यः मृतवत्सः इति वदति, एषः गर्दभः इति वदति, अथवा एषः प्राणी मायावी स्यात्, अतः विभिन्नरूपेण दृश्यते, अतः एषः मया न नेतव्यः इति। एवं चिन्तयित्वा सः अजं परित्यज्य धावितवान्। ते त्रयः अपि धूर्ताः अजं गृहीत्वा मारयित्वा यथेष्टं खादितवन्तः। धन्यवादः। मम नाम तान्या। अहं 6ठी कक्षायां पठामि। वयम् एकं गीतं गायामः। मया सह मम सखी रुचिका एवं राशि अस्ति। वयम् आशां कुर्मः भवन्तः अवश्यमेव श्रण्वन्तु। शक्तिसंवृतं युक्तिसंवृतं शक्तिसंवृतं युक्तिसंवृतं शक्तियुक्तिसंवृतं भवतु भारतम्। शक्तियुक्तिसंवृतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। शक्तिसंवृतं युक्तिसंवृतं शक्तिसंवृतं युक्तिसंवृतं शक्तियुक्तिसंवृतं भवतु भारतम्। शक्तियुक्तिसंवृतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतम्। शस्त्रशास्त्रधारकं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। रीतिसंस्कृतं नीतिसंस्कृतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिनीतिसंस्कृतं भवतु भारतम्। रीतिनीतिसंस्कृतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। कर्मनेष्ठिकं धर्मनेष्ठिकं कर्मनेष्ठिकं धर्मनेष्ठिकं कर्मधर्मनेष्ठिकं भवतु भारतम्। कर्मधर्मनेष्ठिकं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भक्तिसाधकं मुक्तिसाधकं भक्तिसाधकं मुक्तिसाधकं भक्तिमुक्तिसाधकं भवतु भारतम्। भक्तिमुक्तिसाधकं भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। मम नाम अक्षतः। अहं 3य कक्षायां पठामि। अहम् एकं वार्तां कथयामि। उपकारी चोरः। कस्मिंश्चित् नगरे कश्चन चोरः आसीत्। सः चौर्ये अतीव निपुणः। एकदा 4 पण्डिताः तद् नगरम् आगतवन्तः। पण्डितानां सविधे अधिकं धनम् आसीत्। तद् धनम् अपहरणीयम् इति चोरः
चिन्तितवान्। अतः सः तेषां स्नेहं सम्पादितवान्। किन्तु पण्डिताः सर्वं धनं दत्त्वा बहुमूल्यानि रत्नानि क्रीतवन्तः। तानि रत्नानि कोशे स्थापयित्वा ततः ते प्रस्थितवन्तः। तदा चोरः चिन्तितवान्, अहम् अपि एतैः सह गच्छामि। मार्गे कुत्रापि एतेषां वधं कृत्वा रत्नानि अपहरिष्यामि। अतः सः तान् उक्तवान्, भोः पण्डिताः, अहं भवद्भिः विना जीवितुं न शक्नोमि। अतः भवद्भिः सह एव आगच्छामि, कृपयानुमतिं यच्छन्तु। पण्डिताः एतत् अङ्गीकृतवन्तः। अनन्तरं ते सर्वे ततः प्रस्थितवान्। मार्गमध्यम् अरण्यम् आसीत्। तत्र किराताः वासं कुर्वन्ति। किरातवस्तौ कश्चन काकः आसीत्। सः विचित्रशक्तिमान्। मार्गे ये गच्छामि तेषां सविधे धनम् अस्ति चेत् सः जानाति, किरातान् सूचयति च। इदानीं पण्डितान् दृष्ट्वा काकः स्वभाषया किरातान् उक्तवान्, रे किराताः, धावन्तु, एतेषां पण्डितानां सविधे धनमस्ति। तदा भवन्तः वशीकुर्वन्तु। तदा पण्डिताः क्षणार्थम् एकम् उपायं चिन्तितवन्तः। ते रत्नानि गीर्णवन्तः। किराताः काकस्य वचनं कृत्वा पण्डितान् बुद्धवन्तः। तेषां वस्त्राणि निष्कास्य सर्वत्र अन्विष्टवन्तः, परन्तु धनं न लब्धम्। तदा किराताः उक्तवन्तः, भोः, धनमस्ति एव, तत् यच्छन्तु, नो चेत् सर्वेषां वधं कृत्वा चर्मविदारय प्रत्यङ्गम् अन्वेषणं कुर्मः। किरातानां वचनं श्रुत्वा चोरः चिन्तितवान्, यदा एते पण्डितानां वधं कृत्वा शरीरे अन्वेषणं कुर्वन्ति तदा रत्नानि लभ्यन्ते। तदा मम शरीरे अपि रलं स्यात् इति ममापि वधं कुर्वन्ति एव। अतः प्रथमं मम वधं कर्तुं वदामि। मम शरीरे तु रलं नास्ति। तद् ज्ञात्वा किराताः पण्डितान् मृचन्ति। मम प्राण अर्पणे पण्डितानां रक्षणं भवतु। अनन्तरं सः उक्तवान्, भो किराताः, अस्माकं सविधे धनं किमपि नास्ति, तथापि संशयः अस्ति चेत् मम वधं कृत्वा पश्यन्तु। किराताः चोरस्य वधनं कृतवन्तः। शरीरे सर्वत्र अन्वेषणं कृतवन्तः, परन्तु कुत्रापि धनं न लब्धम्। तदा ते काकस्य वचनम् एव अस्त्यं स्यात् इति चिन्तयित्वा क्षमायाचनं कृत्वा तान् पण्डितान् सगौरवं ततः प्रेषितवन्तः। अस्तु, धन्यवादः। मम नाम मयङ्कः। अहं
षष्ठं कक्षायां पठामि। वयं नाटकं कुर्मः। मया सह मम सहपाठी मेहुलः एवं तान्या अस्ति। कृपया शृण्वन्तु। राकेश, कुत्र असि? अत्र आगच्छ। आम् अम्ब, कथय किं कार्यकर्वाणि? अहतप्तातः कार्यालयात् विलम्बेन आगमिष्यति। त्वम् आपं गच्छ, वस्तूनि आनय। वस्तूनां नामावली अपि अत्र अस्ति। अस्तु, स्यूतं ददातु। वस्तूनां नामावलीम् अहं स्वीकरोमि। स्वीकुरु, धनम् अपि नय। अम्ब, इतोपि एकं वस्तु स्वीकर्वाणि। चाकलेहम् इच्छति खलु वत्यस्? जानतु, अधिकं चाकले खादानं स्वास्थ्याय हानिकारं भवति। केवलम् अद्य एव स्वीकरोमि। अस्तु, मार्गे यानानां गतिं पश्यतु, अनन्तरं सावधानं पारं गच्छतु। आम्, अहं गच्छामि। महोदय, कृपया एतां नामावलीं पश्यन्तु, वस्तूनि च ददातु। पश्यामि। मुद्गः अर्धकिलोमीटः, गुडः 1 किलोमीटः, शर्षपः पादकिलोमीटः, शर्कराः 1 किलोमीटर्, द्विदलम् 1 किलोमीटर्, सर्वं सिद्धम् अस्ति। स्यूतं तत्र स्थापयामि। अस्तु, कति रूप्यकाणि यच्छामि? 460 च रूप्यकाणि ददातु। महोदय, नीलवर्णलेखनी अस्ति किम्? आम् अस्ति। एकां चाकलेहम् एकां लेखनी च ददातु। तस्य मूल्यम् अपि योजयतु। अस्तु, लेखन्या 20 रूप्यकाणि, चाकलेहस्य 10 रूप्यकाणि च योजयामि। आहत्य 90,400 रूप्यकाणि ददातु। आम्, 500 रूप्यकाणि सन्ति। स्वीकरोतु। अवशिष्टानि च ददातु। सर्वस्यूते स्थापितम् अस्ति। 10 रूप्यकाणि अवशिष्टानि स्वीकरोतु। अस्तु, धन्यवादः। पुनरपि आगच्छतु। मम नाम ऋषिका। अहं 4th कक्षां पठामि। अहम् एकं वार्तां वयामि। 4th मूर्खपण्डितम्। कस्माञ्चित् ग्रामे 4 स्नेहिताः आसन्। तेषु 3 शास्त्रतु पारङ्गताः, परन्तु बुद्धिरहिताः। अपरः तु शास्त्रं किमपि न जानाति, परन्तु बुद्धिमान्। एकदा ते चिन्तितवन्तः। देशान्तरं गत्वा महाराजस्य पुरतः अस्माकं पाण्डित्यं प्रदर्श, धनसम्पादनं करणीयम्। एवं चिन्तित्वा ते देशान्तरं प्रस्थिताः। मार्गे ते एकस्य मृतसिंहस्य अस्थिनि योगेन तदा प्रथमः उक्तवान्, भो सुहृद, अस्माकं विद्यायाः परीक्षा कृतम्। एषः उत्तमः अवसरः। वयम् एतः सिंहं जीवसहितं करवाम। अनन्तरं सः सिंहस्य अस्थिनि योगेन कर्मेण योजितवान्। द्वितीयः तत्र रक्मांसचर्मादिकं संयोजितवान्। तृतीयः यदा तस्य जीवदानं कर्तुम् उद्युक्तः तदा शास्त्रज्ञानं न रहितं। चतुर्थः उक्तवान्, भो, यदि एषः सिंहः जीवितः भवेत् तर्हि अस्मान् मारितवान् एतः तस्य जीवदानं न करणीयम् इति। तदा तृतीयः उक्तवान्, मूर्ख, मया अपि मम विद्यायाः परीक्षा करणीयम् अस्ति, अतः अहं जीवदानं करोमि एव इति। तदा चतुर्थः, तर्हि भवान् एकं क्षणं तिष्ठतु, अहं वृक्षम् आरोहामि इति उक्तवान्। एकं वृक्षम् आरुद्धवान्। तृतीयः सिंहस्य जीवदानं कर्तुवान्। तदा
सजीवतं गतः सः सिंहं त्रीन् अपि पण्डितान् मारितवान्। तृतीयः ततः निर्गतः च अनन्तरं चतुर्थः वृक्षतः अवतर्य ग्रामम् आगतवान्। अतः पण्डितः वदन्ति विद्यायाः परीक्षाया बुद्धि एव गरीयसी। धन्यवाद। मम नाम दर्शः। अहं षष्ठं कक्षायां पठामि। वयं गीतं गायामः। मया सह अक्षरदत्त एवं मयङ्कः अस्ति। शूरावयं शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां दृढमानसा गतलालसा प्रियसाहसा सततम् जनसेवका अतिभावुका शुभचिन्तका नियतम् शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां धनकामना सुखवासना न च वञ्चना हृदये ऊर्जस्वला वर्चस्वला अतिनिश्चला विजये शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां गतभीतयो धृतनीतयो दृढशक्तयो निखिला यामो वयं समरान्दलं विजयार्थिनो बालः शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां जगदीश हे परमेश हे सकलेश हे भगवन् जय मङ्गलं परमोज्ज्वलं नो रेहि परमात्मनो शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां शूरावयं शूरावयं। धन्यवाद। मम नाम अक्षरः। अहं षष्ठं कक्षायां पठामि। अहं दयानन्द सरस्वती नाम परिचय वदामि। स्वामी दयानन्द सरस्वती भारतस्य प्रमुखः समाजसुधारकः आसीत्। अध्यात्मविषये तस्य विशेषरुचिः आसीत्। तस्य जन्म भारतस्य गुजरातान्ते फरवरी मासस्य 12 दिनाङ्के अभवत्। स्वामी दयानन्द सरस्वती आर्यसमाजस्य स्थापना कृतवन्तः। सः वैदिकशिक्षायां पुनरुत्थानाय प्रचाराय च कार्यं कृतवान्। सः महिलाशिक्षायां महिलासशक्तीकरणे च बलं दत्तवान्।
अस्प्रवयशता जातिभेदः इत्यादीनां सामाजिकदोषाणां विरुद्धम् अपि स्वरम् उत्थापितवान् स्वामी दयानन्द सरस्वती एककृतस्य सदृढस्य च भारतस्य पक्षे आसीत्। सः जनान् वैदिकसिद्धान्त आधारितं जीवनं जीवितुं प्रभावितं कृतवान्। सत्यप्रकाशः इति तेन लिखितः महत्त्वपूर्णः ग्रन्थः अस्ति। धन्यवाद। तो सौ श्रोता मित्रों, અમારી શાળા ઓમ દયાનંદ આર્ય વૈદિક વિદ્યાલય અંજારના બાળકો દ્વારા જે સંસ્કૃતમાં પ્રસ્તુતિ જે કરી છે એ આપ સૌને ખૂબ જ ગમી હશે, કેમ કે આમ તો આપણે બહુ વિદ્યાર્થીઓના પ્રોગ્રામને સાંભળતા હોઈએ છીએ, પણ આજે આપણે કંઈક અલગ જ કે જે સંસ્કૃતમાં જે ભાષાનો ઉપયોગ ધીરે ધીરે ખૂબ ઓછો થઈ જતો રહ્યો છે એવો જ પ્રોગ્રામ આજે આપણે સૌએ સાંભળ્યો છે. આશા રાખું છું આપણે સૌને ખૂબ જ આ પ્રોગ્રામ ગમ્યો હશે. અસ્તુ. તો બાળમિત્રો, હમણાં જ આપ સાંભળી રહ્યા હતા સંસ્કૃત સપ્તાહને અનુલક્ષીને વિશેષ સંકલિત કાર્યક્રમ સંસ્કૃતમ વદતુ, અને આ કાર્યક્રમ આપી રહ્યા હતા ઓમ દયાનંદ આર્ય વૈદિક પબ્લિક સ્કૂલ અંજારના બાળમિત્રો. તો આ સાથે જ આજનો કિલ્લોલ કાર્યક્રમ અહીં જ સમાપ્ત થયો. ફરી મળીશું આવતા રવિવારે સાંજે 6:30 વાગ્યે આકાશવાણીના ભુજ કેન્દ્ર પર. ત્યાં સુધી આવજો બાળમિત્રો. આવજો જિજ્ઞાબેન. આવજો બાળમિત્રો.